त्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवम् देहो न खलु कुशलः स्पन्दितुमपि अलस्त्वामाराध्याम् हरिहर प्रणन्तुम् सोतुम् वा कथमकृत प्रभवति नीयां सम्पांसु तव चरणपङ्केरुहभवम् विरिञ्चित् सञ्चिन्वन् विरचयति लोकान विकलम् महत्येनम् शौरिः कथमपि सहस्रेण शिरसाम् हरः संशुद्ध्यैनम् भजति भसितो धूलनविधिम् अविद्यानामन्तः तिमिरमिहिर द्वीपनगरी जडानाम् चैतन्या सवकमकरन्दश्रुतिझरी दरिद्राणाम् चिन्तामणि गुणनिका जन्म जलधौ निमग्नानाम् दंशा मुररिपुवराहस्य भवति पानिभ्याम अभयवरदो दैवतगणः त्वमेका नैवासी प्रकटितवराहीत्यभिनया भया द्रातुं दातुं फलमपि च वाञ्छा समधिकम् शरण्ये लोकानां तव हि चरणा वेदनिपुनौ <laughs> जन सौभाग्य जननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वाम् नत्वा रविनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुपौष्पम् मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलय मरुदा तथाप्येकः सर्वम् हिमगिरिसुते कामपि कृपाम् अपाङ्गा लब्ध्वा जगदिगमनङ्गो विजयते वलत्काञ्ची दाम करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणत शरच्चन्द्र वदना धनुर्बाणान् पाशम् शृणिमपि दधाना करतलैः पुरुषिका सुधा सिन्धोर्मध्ये टपि वाटी परिवृते महिद्वीपे दीपो भवनवति चिन्तामणिगृहे शिवाकारे वञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी महीमूलाधारे कमपि मणिपूरे हुतवहम् स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रू मध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारासारैः शरणयुगलान्तर्विगलितैः प्रपञ्चम् सिञ्चन्ति पुनरपि रसाम्नायमहसः